इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। प्रथमं मुख्यः वार्ताः। केन्द्रं सोमवासरात् सर्वेभ्यः राज्येभ्यः केन्द्रशासित प्रदेशेभ्यः कोविड सूची औषधेः 75% उपलब्धिं कारयिष्यति। देशे इदानीं यावत् 27,23,00,000 अधिकेभ्यः कोविड सूची प्रदत्ता। संक्रमणात् स्वस्थीभूता मितिः एधित्वा 96%-तः अधिका जाता। अपि च केन्द्र प्रशासनेन राज्यानि केन्द्र शासित प्रदेशाश्च चिकित्सकानां स्वास्थ्यकर्मीणां च उपरि आक्रामकैः सह कठोरतया व्यवहर्तुम् उक्तम्। केषुचित् राज्येषु कोरोना पूर्णपिधाने शैथिल्यं भजमानम् अस्ति। एतादृश समये निवेदनम् अस्ति कीदृशम् अपि प्रमादं न कुर्वन्तु। यावद् आवश्यकं न भवेत् गृहात् बहिः न गच्छन्तु। अनेन सहैव सरलानाम् उपायानां पालनं कृत्वा सुरक्षिताः भवेयुः। मुखावरकं धारयन्तु, द्विगजपरिमितां सुरक्षितां दूरीं स्थापयन्तु, बारं बारं हस्तौ प्रक्षालयन्तु, मुखं च प्रक्षालयन्तु, सूची औषधिं कारयन्तु। कोविड रोगेण सम्बद्धानां ज्ञानार्थं मार्गदर्शनार्थं च राष्ट्रिय सहयोगी दूरवाणी कार्यं कुर्वन्ती अस्ति। संख्या 0111239780464 अपि च 1075 अस्ति। इदानीं वार्ताः विस्तरेण। केन्द्र प्रशासनं भारतदेशस्य सर्वेभ्यः राज्येभ्यः केन्द्रशासित प्रदेशेभ्यः 75% सूची औषधिं प्रदास्यति। कोविड 19 सूची अभियाने तीव्रता प्रदानाय सोमवासरात् आरभ्य राज्येषु केन्द्र शासित प्रदेशेषु च केन्द्र प्रशासनं निःशुल्कं कोविड सूची वितरणं आरम्भयिष्यते। सूची अभियानस्य अस्मिन् चरणे सम्पूर्ण कोविड सूचीनां 75% सूची ही केन्द्र प्रशासनं निःशुल्कं प्रदास्यति। अभियानेऽस्मिन् 18-तः 44 आयुवर्गपर्यन्तम् अपि च अन्येषां ज्येष्ठानाम् आयुवर्गाणां कृते च भविष्यति। इदानीं पर्यन्तं 50% सूची केन्द्र सर्वकारेण प्रदीयते। 5% यः वस्तु सेवा करः भवति तद् अपि केन्द्र प्रशासनं प्रदास्यति, अतः जनानां कृते निःशुल्कं सूची भविष्यति। देशे इदानीं यावत् 23,00,027,00,000 अधिकाः जनाः कोविड सूचीकृताः। स्वास्थ्य परिजन कल्याण मन्त्रालयस्य अधिकारिणा प्रोक्तं यत् गत 24 होरायां 33,00,000 अधिकाः जनाः सूचीभूताः। देशे कोविड रोगिणां संख्यायां न्यूनता जाता। इदानीं 21,60,007,00,000 रोगिणः सन्ति। गत 24 होरायां 53,00,760,000 रोगिणां कोरोना संक्रमणं पुष्टम् अभूत्। केन्द्र प्रशासनं राज्यानि केन्द्र शासित प्रदेशान् स्वास्थ्य कर्मिणाम् उपरि आक्रामकैः कठोरतया व्यवहर्तुम् उक्तवत्। जून मासस्य 21 दिनांके अन्ताराष्ट्रिय योग दिवसस्य मुख्य कार्यक्रमं सम्बोधयिष्यति प्रधानमन्त्री नरेन्द्र मोदी। 7 अन्ताराष्ट्रिय योग दिवसस्य मुख्य कार्यक्रमे आभासीय माध्यमेन सम्बोधयिष्यति प्रधानमन्त्री नरेन्द्र मोदी। कार्यक्रमस्य प्रसारणं दूरदर्शनस्य सर्वेषु केन्द्रेषु प्रातः 6:30 भविष्यति। आयुष राज्यमन्त्री किरेन रिजिजू अपि राष्ट्राय सम्बोधनं प्रदास्यति। अपि च मोरारजी देसाई राष्ट्रिय योग संस्थानेन प्रदर्शनं भविष्यति।